अथ षष्ठं दशकम् एवं चतुर्दशजगन्मयताङ्गतस्य पातालमीश तव पादतलं वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानू किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धव पुषे भगवन्नमस्ते त्वद्ब्रह्म रन्ध्रपदमीश्वरविश्वकन्द छन्दाप्सि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहम् पक्ष्माणिरात्रिदिवसं सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्युगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च शमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलं वचनमीशकुन्तपङ्क्तिः सिद्धादयस्वरगणामुखरन्ध्रमग्निः देवा भुजास्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहाह्वसनं तु सन्ध्ये शेफप्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणापदयोर्नखास्ते हस्त्युष्प्रसैन्धवमुखागमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहुच्चारुरुयुग्मचरणं करुणामुधेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति नाड्यः सरित्समुदयस्तरवश्चरोमजीयादिदं वपुरनिर्वचनीयमेषदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् श्रीहरये नमः